नमस्कारः। अद्य भारतसर्वकारेण प्रायोजितायां ई-स्नातकोत्तरपाठशालायां भवतां समेषां स्वागतं मया अत्र विधीयते। अद्यतनीयः यः खलु पाठः वर्तते 31तमः पाठः कालमानम्। एवञ्च यत् खलु पत्रं वर्तते षोडशं पत्रं ज्योतिषशास्त्रेतिहासः स्वशास्त्रीयनिबन्धश्च। वस्तुतः पाठेऽस्मिन् कालमानस्य चर्चा वर्तते। यथा वयं जानीमः यत् अयि भो मित्राणि, कालं श्रुत्वा कोऽपि जनः भयम् अनुभवति यत् कालमिदम् ओहो, तत्र किं भवति यत् कालस्य चर्चा मुख्यत्वेन कलनात् भवति वा भक्षणात् भवति। सूर्यसिद्धान्तेऽपि उक्तं वर्तते यत् लोकानाम् अन्तकृतकालः कालोऽन्यः कलनात्मकः वा। गीतायामपि उक्तं वर्तते कालः सृजति भूतानि कालः संहरते प्रजा। अर्थात् संहारत्वेन कालस्य भयोत्पादकत्वं स्वयमेव सिद्ध्यति। परञ्च चेत् कलनात् कालस्य व्याख्या यदि क्रियते तदा तु समयमापकस्य चर्चा सामान्येन समायाति। अतः पाठेऽस्मिन् कलनात्मक कालस्य चर्चा वयं करिष्यामः अग्रे। अयि भो मित्राणि, यथा वयं जानीमः यत् पाठस्य अध्ययनात् पूर्वं कानिचित् उद्देश्यानि प्रतिपादितानि सन्ति पूर्वदेव। अतः पाठेऽस्मिन् प्रतिपादितानाम् उद्देश्यानां चर्चा अत्र मया क्रियते। यत् खलु प्रथमम् उद्देश्यं वर्तते तद्वर्तते कालस्य परिचयप्रतिपादने दक्षः भविष्यति। अर्थात् यः खलु पाठः पठिष्यति स तु कानि सन्ति कालमानानि, अर्थात् कालमानानां भेदोपभेदाः कानि च सन्ति तेषामपि प्रतिपादने वा। कालमानस्य किं स्वरूपं भवति, अर्थात् सौरमानं केन प्रकारेण समायाति, चान्द्रमानं केन प्रकारेण समायाति वा। अनेन प्रकारेण नवविधमानानां परिचयप्रतिपादने दक्षः भविष्यति। तदनन्तरं वर्तते यत् खलु अपरम् उद्देश्यं मूर्तकालस्य स्वरूपप्रतिपादने दक्षः भविष्यति। अर्थात् वस्तुतः कालस्य द्विविधं विभाजनं ज्योतिषशास्त्रे प्राप्यते। प्रथमं तावत् मूर्तकालः, अपरस्तावत् अमूर्तकालः। अत्र अमूर्तकालस्य चर्चा सामान्येन न समायाति। कथं? यत् सामान्य व्यवहारे अनुपयोगत्वात्। तदनन्तरं मूर्तकालस्य चर्चा अस्माभिः क्रियते। अतः यः खलु पाठः पठिष्यति स तु मूर्तकालस्य किं स्वरूपं वर्तते, किं लक्षणं वर्तते, अस्य ज्ञानेन किं भविष्यति, ऋतोः परिवर्तनं केन प्रकारेण भवति, वर्षस्य परिवर्तनं केन प्रकारेण भविष्यति इत्यादिकानां समेषां प्रश्नानाम् उत्तरं दातुं समर्थः भविष्यति। तदनन्तरं कालपुरुषस्य स्वरूपज्ञाने दक्षः भविष्यति। समस्तजगदिदं काले एव तिष्ठति, एवञ्च कालस्य अधिष्ठाता कालपुरुषः वर्तते। कालपुरुषस्य स्वरूपविषये वस्तुतः सर्वेषु शास्त्रेषु पुराणेष्वपि चर्चा समायाति। यत् कालस्य किं स्वरूपं वर्तते, अनेनैव प्रकारेण अस्य किं लक्षणं वर्तते, अस्य किं फलं भविष्यति इत्यादिकानां विविधप्रश्नानां ज्ञाने प्रतिपादने वा दक्षः भविष्यति। तदनन्तरं यत् खलु अपरम् उद्देश्यं वर्तते तद्वर्तते विविधदिनरात्रिमानानां ज्ञाने प्रतिपादने वा कुशलः भविष्यति। अर्थात् यः खलु पाठः पठिष्यति स तु विविधदिनरात्रिमानानाम्, अर्थात् ब्रह्मणः दिनरात्रिमानं, पितॄणां दिनरात्रिमानम्, अनेनैव प्रकारेण भूस्थानां मानवानां दिनरात्रिमानम् एतेषां प्रतिपादनेऽपि दक्षः भविष्यति वा कुशलः भविष्यति। तदनन्तरं किं वर्तते उद्देश्यम्? अमूर्तकालस्य ज्ञाने वा अमूर्तकालस्य ज्ञानं करिष्यति यः खलु पाठः पठिष्यति। तदनन्तरं पाठेऽस्मिन् कालबोधक शब्दाः सन्ति केचन। तदनन्तरं यः खलु पाठः पठिष्यति स तु कालबोधकशब्दज्ञाने दक्षः भविष्यति।
वस्तुतः यथा वयं जानीमः इभो मित्राणि यत् ज्योतिषशास्त्रं कालविधायकशास्त्रं वर्तते, अर्थात् कालस्य विधानम् एव कालेऽस्मिन् भवति। अतोस्माद् एव कारणात् कालविधानत्वादेव ज्योतिषशास्त्रस्य अंगत्वं सिद्ध्यति। केन प्रकारेण? तत्र उक्तमपि वर्तते यत् वेदास्तावद् यज्ञकर्म प्रवृत्ताः यज्ञा प्रोक्तास्ते तु कालाश्रयेण शास्त्राद् अस्मात् कालबोधो यतः स्यात् वेदांगत्वं ज्योतिषस्योक्तमस्मात्। अनेनैव प्रकारेण वेदचक्षुस्मृतम् अनेन प्रकारेण ज्योतिषस्य विषये उक्तं वर्तते यत् ज्योतिषशास्त्रं तु काल चक्षुषत्वेन तिष्ठति। अनेनैव प्रकारेण अग्रे कथितं वर्तते श्रोत्रमुक्तं निरुक्तं च कल्पः करौ या तु शिक्षा तु वेदस्य सा नासिका पादपद्मद्वयं छन्द आद्यर्बुधैः। अर्थात् ज्योतिषशास्त्रं तु चक्षुषांगत्वेन तिष्ठति। अस्य वैदिक वक्तुं शक्यते यत् वैदिकज्योतिषे तत्र उक्तमपि वर्तते कालज्ञानं प्रवक्ष्यामि लगधस्य महात्मना इति वेदांगज्योतिषे वर्तते। कलसंख्यायने इति धातोः व्युत्पन्नः कालशब्दः गणनार्थं प्रयुक्तो भवति। वस्तुतः सर्वाणि कार्याणि काले एव सम्पन्नाः भवन्ति। केन प्रकारेण? गीतायामपि उक्तं वर्तते यत् कालः सृजति भूतानि कालः संहरते प्रजा कान्तः सपक्कस्तेनैव सहा व्यक्ते लयं व्रजेत्। अत्र कालः समयवाचको वर्तते। श्रीमद्भागवते उक्तमपि वर्तते यत् कार्याणां परिणामः अस्मिन् काले एव भवति, किन्तु कालः स्वयं निर्विशेषोऽस्ति, अप्रतिष्ठितो वर्तते, आद्यन्तरहितो वर्तते। केन प्रकारेण? तत्र उक्तं श्रीकृष्णेन गुणव्यतिकराकारो निर्विशेषो प्रतिष्ठितः पुरुषस्तदुपादानम् आत्मानं लीलया सृजत्। अनेनैव प्रकारेण विश्वं वै ब्रह्म तन्मात्रं संस्थितं विष्णुमायया ईश्वरेण परिच्छिन्नं काले नाव्यक्तमूर्तिना श्रीमद्भागवत महापुराणे इत्थमपि उक्तं वर्तते तृतीये स्कन्धे। एवं कालस्य द्विविधः भावः दृश्यते सृष्टेः। तत्र सृष्टि संचालकः पालकः संहाररूपः, अपरः तावत् कालः गणनात्मकः वर्तते। अस्य प्रथमस्वरूपं महाकाल नाम्ना पुराणेषु वेदेषु वा व्यवह्रियते। अस्य द्वितीयः गणनान् योग्यस्वरूपः ज्योतिषशास्त्रस्य प्रतिपाद्य विषयोऽस्ति, अतः अस्यैव चर्चा वयं करिष्यामः। कलनयोग्यः कालोऽपि द्विविधो भवति, स्थूलकालः मूर्तकालो वा सूक्ष्मकालः अमूर्तकालो वा। मूर्तकालस्य व्यवहारः स्थूलकालत्वेन भवति, अमूर्तकालस्य व्यवहारः सूक्ष्मकालत्वेन भवति। पश्यन्तु तावत् आलेख्येऽस्मिन्। प्रथमं तावत् कालः द्विधा विभज्यते, महाकालः गणनीयकालः भेदात्। तदनन्तरं गणनीयकालोऽपि द्विधा विभज्यते, अर्थात् स्थूलकालः मूर्तकालो वा सूक्ष्मकालः एवञ्च अमूर्तकालो वा। सूर्यसिद्धान्तेऽपि उक्तं वर्तते यत् लोकानामन्तकृतकालः कालोऽन्यः कलात्मकः स द्विधा स्थूल सूक्ष्मत्वान् मूर्तश्चामूर्त उच्यते। अर्थात् यः खलु गणनात्मकः कालः वर्तते स एव स्थूलकालः वर्तते, एवञ्च यः खलु सूक्ष्मकालः वर्तते स तु अमूर्तत्वेन तिष्ठति। तस्य व्यवहारः तस्य उपयोगः सामान्यतया मानवानां जीवने व्यवहारे वा नैव भवति एव। प्रथमं तावत् यः खलु मूर्तकालः वर्तते अस्य वर्णनं मया अत्र क्रियते। मूर्तकालस्य चर्चा वस्तुतः घटी पलादिभिः वा प्राणैः प्राणाद्यारभ्य तत्र आकल्पान्तं भवति। अर्थात् प्राणाद् एव विनाडी इत्यस्य अवबोधः अस्माभिः क्रियते, एवञ्च सौरवर्षैः तत्र कल्पस्य चर्चा शास्त्रेषु कृतमस्ति। स्थूलकालस्य मूर्तकालस्य वा परिचय प्रसंगे कानिचित् पदानि सन्ति येषां ज्ञानम् अस्माभिः अवश्यमेव कर्तव्यं। प्रथमं षड् प्राणः इत्युक्ते एकविनाडी फलं वा, षष्ठिविनाडी इत्युक्ते एकनाडी, अनेनैव प्रकारेण षष्ठिनाडी इत्युक्ते एकनाक्षत्रम् अहोरात्रं, 30 नाक्षत्रम् अहोरात्रम् इत्युक्ते एकमासः।
तदनन्तरं प्रथमदिनस्य सूर्योदयात् आरभ्य अपरदिनस्य सूर्योदयपर्यन्तं कालः श्रावणं दिनं भवति। इत्यनेन प्रकारेण नवविधमानानां चर्चा अत्र प्राप्यते। केन प्रकारेण? ब्राह्मं दिव्यं तथा पैत्रं प्राजापत्यं च गौरवं सौरं च सावनं चान्द्रम् आर्च्यं मानानि वैनवा। अर्थात् अत्र स्थूलकालस्य नवधा विभाजनं भवति। प्रथमं वर्तते ब्राह्ममानं, द्वितीयं वर्तते दिव्यमानं, तृतीयं वर्तते पैत्रमानं, चतुर्थं वर्तते गौरवमानं, पंचमं वर्तते सौरमानं, तदनन्तरं श्रावणमानं, तदनन्तरं चान्द्रमानं, तदनन्तरं आर्चमानम् इति तु नवविधमानानि सन्ति एव। अत्र प्रथमं तावत् ब्राह्ममान विषये यदा विचार्यते, अर्थात् ब्रह्मणः इदं ब्राह्मम्, अर्थात् ब्रह्मणः दिनं यद् भवति तदेव ब्राह्ममान नाम्ना व्यवह्रियते। वस्तुतः किं भवति यत् प्रथमं तावत् सौरवर्षस्य चर्चा अस्माभिः क्रियते, अर्थात् मेषाद् वा अश्विन्याद् आरभ्य पुनः यदा सूर्यः अश्विनी नक्षत्रे समागच्छति तदा तस्य एक भगणपूर्तिः भवति। तेनैव माध्यमेन वा तेनानुरोधेनैव सौरवर्षस्य उत्पत्तिः भवति। तत्र 4 3 2 0 0 0 0 इति मानात्मकं तत्र एकः युगः भवति वा एकं युगं भवति अनेन मानेनैव। तदनन्तरम् इति तु महायुगपदेन अभिहितो भवति वा वस्तुतः इत्थमपि वक्तुं शक्नुमः यत् 4 3 2 0 0 0 यदा क्रमशः 1 2 3 4 इत्यनेन संगुण्यते तदा किं भवति यत् प्रथमं तावत् एकेन संगुण्यते तदा कलि इत्यस्य मानं समागच्छति, पुनः 2 इत्यनेन यदा गुण्यते द्वापरयुगस्य मानं समायाति, 3 इत्यनेन गुण्यते तदा त्रेतायुगस्य मानं समायाति, एवं च 4 गुण्यते तदा किं भवति, तदा तु सतयुगस्य मानं समायाति। अनेनैव प्रकारेण इत्थं युगसहस्रेण भूतसंहारकारकः, अर्थात् अनेनैव मानेन युगसहस्रात्मकस्य ब्रह्मणः दिनं भवति। इदमेव तेनानुरोधेनैव वस्तुतः ब्रह्मणः 100 जीवति वा 100 वर्षायुष्यं सम्पूरयति। अतएव उक्तं वर्तते यत् ब्रह्मणः दिनादौ सृष्टिः दिनान्ते लयः च भवति। कथं यत् ब्रह्मणः आकल्पान्तं रविं पश्यति अतस्माद् एव कारणात् ब्रह्मणः दिनं वा ब्रह्मणः रात्रिश्च सम्भवति एव। तदनन्तरं वर्तते दिव्यमानम्, अर्थात् देवानामिदं दिव्यं। वस्तुतः शास्त्रेषु यथा प्रतिपादितं वर्तते यत् देवाः सुमेरौ वसन्ति एवञ्च दैत्याः कुमेरौ वसन्ति। सुमेरुः इत्यस्य स्थितिः उत्तरी ध्रुवे वर्तते एवञ्च कुमेरुः इत्यस्य स्थितिः दक्षिण ध्रुवे वर्तते। सुमेरौ देवाः निवसन्ति, कुमेरौ दैत्याः निवसन्ति। अतस्मादेव कारणात् तेषां खमध्यः ध्रुवस्तु तेषां खमध्ये भवति। अनेनैव प्रकारेण चेत् क्षितिजस्य विचारः यदि क्रियते तदा किं भवति यत् ध्रुवात् 90 विहितं वृत्तं तत्तु नाडीवृत्तं भविष्यति, एवं तदेव नाडीवृत्तं देवानां दैत्यानां कृते उभयोः कृते तत्तु क्षितिजवृत्ते भविष्यति नाडीवृत्तम्। विचारणीयोऽयं प्रश्नः, यदा सूर्यः नाडीवृत्तात् उत्तरदिशि गच्छति तदा देवानां दिनं भवति। केन प्रकारेण, अर्थात् मेषादि षड्राशयः तत्र नाडीवृत्तात् उत्तरे सन्ति एवञ्च तुलादि षड्राशयः नाडीवृत्तात् दक्षिणे स्थिताः सन्ति। अतः सूर्यः चेद् मेष वृष मिथुन कर्कट सिंह कर्क सिंह कन्या तुला कन्यांतं वा इत्थं वक्तुं शक्नुमः यत् आकन्यांतं चेत् भवति तदा देवैः सूर्यस्य दर्शनं संजायते। अनेनैव प्रकारेण चेत् सूर्यः दक्षिणगोलार्धस्थः स्यात् तदा दैत्यानां कृते दिनं भवति। अनेनैवानुरोधेन तत्र मध्याह्नकालस्य व्यवस्था क्रियते, एवं च
अर्धरात्रि इत्यस्यापि व्यवस्था क्रियते, सूर्योदयस्य व्यवस्था क्रियते, सूर्यास्तस्य च व्यवस्था क्रियते। यदा सूर्यः मेषादौ स्यात् तदा देवानां कृते सूर्योदयः भवति। एवञ्च यदा सूर्यः कन्यान्ते स्यात् तदा देवानां कृते तु रात्रि दिनान्तो भवति वा सायङ्कालः भवति। यस्तु देवानां सूर्योदयः भवति तत्तु दैत्यानां कृते सूर्यास्तकालः वर्तते। एवञ्च यदा दैत्यानां सूर्यास्तकालः भवति तदा देवानां कृते सूर्योदयो भवति। अनेनैव प्रकारेण एक सौरवर्षस्य देवानां कृते दिनं भवति वा अहोरात्रं भवति। इदमेव वर्तते सौरमानं। तदनन्तरं ब्राह्मं दिव्यं तदा आयाति प्रजापत्यं। प्राजापत्यमाने किं भवति यत् युगानां सप्ततिः सैका मनवन्तरमिहोच्यते इति व्याख्याशास्त्रे प्रतिपादितं वर्तते। अर्थात एक सप्तति महायुगानां एक मनोहमानं भवति। एवञ्च अनेनैव प्रकारेण एक सप्तति युगस्य महायुगस्य एक मनोहमानं भवति। इदमेव वर्तते प्राजापत्यमानं। तदनन्तरं वर्तते पैत्रमानं। पैत्रमाने किं विशिष्टं वर्तते इत्यस्यापि वर्णनं मया क्रियते। वस्तुतः किं भवति यत् पुराणेष्वपि धर्मशास्त्रेष्वपि प्रतिपादितं वर्तते यत् वस्तुतः पितरः चंद्रपृष्ठस्थाः सन्ति। अर्थात पितरः चंद्रपृष्ठे वसन्ति। चंद्रपृष्ठस्थ पितरः कदा सूर्यं पश्यन्ति इत्यस्यापि वर्णनं शास्त्रे वर्तते। अर्थात यदा सूर्यः तेषां मध्ये स्यात् तदैव तेषां मध्याह्नं भविष्यति। इति कथं भविष्यति? यदा भूसूर्ययोर्मध्ये चन्द्रः आगच्छति वा इयं स्थितिः अमान्ते भवति। केन प्रकारेण? वस्तुतः उक्तमपि वर्तते दर्शः सूर्येन्दुसङ्गमः वा इत्थमपि वक्तुं शक्नुमः। अर्थात एक सूर्येन्दुसङ्गमकालात् अपर सूर्येन्दुसङ्गमकालः चान्द्रमासः। अर्थात यदा अस्माकं कृते अमावस्या भवति तदा तदेव अमावस्या पितॄणां कृते तु मध्याह्नरूपेण तिष्ठति। अनेनैव प्रकारेण तत्र पैत्रमानस्य चर्चा वर्तते। तदनन्तरं समायाति सौरमानम्। एक सूर्योदयात् सूर्यस्य मध्यमागत्या चेद एकस्मिन् दिने यावन्मिते अग्रे गच्छति तदेव सौरमानम्। अर्थात सूर्यस्य गतिः वर्तते 59 कला 8 विकला। एतन्मितेन मध्यमगत्या यदा सूर्यः अग्रे गच्छति तदा तस्य एकं दिनं भवति इत्यर्थः। अनेनैव प्रकारेण समागच्छति चान्द्रमानं। चान्द्रमाने किं भवति यत्? चान्द्रमाने किं भवति यत् तत्तु अमान्ताद् अमान्तं यावत् स चान्द्रो। अर्थात चान्द्रमाने किं भवति यत् अमान्ताद् अमान्तं यावत् स चान्द्रो। अर्थात अमान्ताद् अमान्तं यावत् चान्द्रमानस्य चर्चा भवति। अर्थात अमान्ते किं भवति यत् अमान्तस्य लक्षणं यत् प्रतिपादितं वर्तते यत् अमया सह वसतौ चन्द्रार्कौ यस्यां सा अमावस्या। अर्थात चन्द्रार्कौ यस्यां साकं निवसन्तः तदा चान्द्रमानस्य परिपूर्तिः भवति इति तु स्पष्टमेव वर्तते। अतः अमान्ताद् अमान्तं चान्द्रमासस्य प्रवृत्तिः भवति। तदेव चान्द्रमासः पितॄणां कृते तु अहोरात्रपदेन अभिहितो भवति। तदनन्तरं समायाति सावनमानं। सावनमाने किं भवति यत् एक सूर्योदयात् अपर सूर्योदयं यावत् सावनमानस्य प्रवृत्तिः वा सावनमानं भवति एव। तदेव 30 सावनदिनैः एकः सावनमासो भवति। एवञ्च सावनमाने किं भवति यत् अहर्गणादिकानां साधनं तु सावने एव भवति। व्रतोपवासयात्रादीनां तु सिद्धिः सावनमानेनैव भवति। अतः सावनमानस्य चर्चा शास्त्रेऽस्मिन् कृतं वर्तते। तदनन्तरं समायाति नक्षत्रमानं। किं भवति नक्षत्रमाने यत् एक नक्षत्रोदयात् अपर नक्षत्रोदयं यावत् नक्षत्रमानस्य चर्चा भवति। नक्षत्रमानं तु 6 घटिकात्मकं वा घटिकात्मकं भवति एव।
अत्र 30 सावनदिनैः एकं तत्र एकः श्रावणमासः भवति एव। एवं शुक्लपक्षस्य प्रतिपत्तिथितः कृष्णपक्षस्य अमावास्यापर्यन्तं 30 दिनानां कालः चान्द्रमासो भवति। ऋते च सूर्यस्य एकसङ्क्रान्तिकालतः अपरसङ्क्रान्तिकालं यावत् सौरमासो भवति। तदनन्तरं 12 सौरमासैः एकं सौरवर्षं भवति। एकेन सौरवर्षेण देवानाम् एकम् अहोरात्रं भवति इत्यर्थः। कालपुरुषस्य किं स्वरूपं वर्तते, कीदृशं वर्तते अस्य स्वरूपम्, अस्य प्रसंगे यदा विचार्यते तदा किं भवति। शब्दकल्पद्रुमे कालपुरुषस्य स्वरूपवर्णनं प्राप्यते। पश्यन्तु तावत् खड्गपाशधरो श्रीमान् कुण्डली कवचान्वितः ऋतुषट्कमयोदार वक्त्रषट्कसमन्वितः मासद्वादशकोद्धाम भुजद्वादशकोद्भटः स्वाकारसमया बहवा वृत्तः किंकरसेनया। अर्थात कालपुरुषः खड्ग पाश कुंडल कवचादिभिः सुसज्जितोऽस्ति। यस्य अंगानि ऋतुषट्कैः 12 मासैश्च निर्मितानि सन्ति। अतः अत्र विविधानि दिनरात्रिमानानि अपि अस्मिन् पाठे प्रतिपादितानि सन्ति। तेषां वर्णनम् अत्र मया क्रियते। संस्कृतवाङ्मये देवासुराणां पितॄणां च अहोरात्रव्यवस्था त्रिमानमेव प्राप्यते। अतः प्रथमं तावत् देवासुरयोः अहोरात्रव्यवस्था मया प्रतिपाद्यते। यदा देवानां दिनं भवति तस्मिन् काले असुराणां रात्रिश्च भवति। एवं च यदा असुराणां दिवसकालः तदा देवानां रात्रिकालः भवति। देवासुरयोः भांसात्मकम् अहोरात्रमेकं दिव्यवर्षं भवति इत्यर्थः। अर्थात अहोरात्रम अर्थात देवानां दिनं तदा असुराणां रात्रिः। यदि देवानां रात्रिः तदा असुराणां दिनं। तत्र षष्ठ्यधिक-300 अहोरात्रात्मकम् एकं दिव्यं सौरवर्षम्। तदनन्तरं किं भवति यत् पितॄणाम् अहोरात्रम् एकस्मात् अमावास्यातः आगामी अमावास्यापर्यन्तं 30 दिनानि वा दिनात्मकम् एकः चान्द्रमासः भवति। अयं कालः पितॄणाम् अहोरात्रो भवति। कृष्णपक्षस्य अष्टमीतः पितॄणां दिनारंभो भवति। शुक्लपक्षस्य अष्टमीतः दिवस इत्यस्य अवसानं भवति। ततः रात्रिः प्रारभ्यते। विविधानि अन्यान्यपि मानानि सन्ति। यथा तु येषां सम्बन्धे मया पूर्वमेव उक्तम्। अर्थात ब्राह्ममानं, दिव्यमानं, पितृमानं, प्रजापत्यमानं, गौरवमानं, शौरमानं, चान्द्रमानं, नाक्षत्रमानानि 9 विधमानानि सन्ति। ऋते च अन्यकालमानानि एवं सन्ति। यथा महायुगं तत्र चतुर्युगानां कालः अर्थात 4 3 2 0 0 0 0 सौरवर्षम्। मनुयुगमानं किं भवति यत् 1 महायुगात्मकं कालः मनवन्तरम् इति कथ्यते। तदनन्तरं ब्राह्ममानं 1 महायुगात्मकं भवति एव। तदेव ब्रह्मणः एकदिनं कथ्यते। एवं एक कल्पात्मकः ब्रह्मणः एकरात्रिः ब्रह्मणः कालः इति कथ्यते। ब्रह्मणः आयुषः प्रमाणं तस्य मानानुसारं 100 वर्षायुष्कं भवति। तत्र ब्राह्म अहोरात्रं तु 2 कल्पात्मकः भवति। षष्ठीकल्पकालः इत्युक्ते 30 ब्राह्म अहोरात्रम् एकः ब्राह्ममासः। 12 ब्राह्ममासः इत्युक्ते 1 ब्राह्मवर्षं। तदनन्तरम् अनेनैव प्रकारेण अनेनैव ब्राह्मवर्षमानेन ब्रह्मणः 100 जीवति। यथा तु कृतयुग इत्यस्य मानं 1728000 भवति। त्रेतायुग इत्यस्य मानं 1296000 भवति। द्वापरयुग इत्यस्य मानं 86400 भवति। कलियुग इत्यस्य किं भवति यत् 43200 भवति। अनेनैव प्रकारेण समाहारेण 4320000 महायुगस्य मानं समायाति। एवंच महायुगानां मानं महायुगमानञ्च ज्योतिषशास्त्र युगचतुष्टयानां मानं महायुगमानञ्च ज्योतिषग्रन्थेषु प्राप्यते। अन्यकालमानानि एवं सन्ति। पश्यन्तु तावत् आलेख्यस्मिन् अन्यकालमानानि एकमन्वन्तरकालः इत्युक्ते 1 महायुगः प्लधन कृतयुगः। एककल्पः इत्युक्ते 1 महायुगम्। एकं ब्राह्मणम् अहोरात्रम् इत्युक्ते 2 कल्पः। 6 महायुगम् अर्थात 15 कृतयुगं। सौरवर्षानुसारं ब्रह्मणः परमायुः किं भवति 3 1 1 0 4 गुणित
10 इत्यस्य पावर 10 इत्यनेन गुण्यते। तदनन्तरम् अमूर्तकालस्य चर्चा अस्माभिः क्रियते। वस्तुतः अमूर्तत्वात् वा अव्यवहारत्वात् अमूर्तकालस्य अमूर्त इति संज्ञा क्रियते। ज्योतिषशास्त्रे कालस्य सूक्ष्मावयवानां विवेचनं प्राप्यते। प्रायः अस्य प्रयोगः व्यवहारकाले न भवति। सूक्ष्मकालस्य अमूर्तकालस्य वा विवेचनं प्राप्यते। सूक्ष्मकालः इत्युक्ते एकत्रुटिः, पद्मपत्रे तीक्ष्णसूचिकाया छिद्रकरणस्य कालः। तदनन्तरं षष्ठीत्रुटिकालः इत्युक्ते एकरेणुः, षष्ठीरेणुः इत्युक्ते एकलवः, षष्ठीलवः इत्युक्ते एकलिक्षकः, षष्ठीलिक्षकः इत्युक्ते एकप्राणः। वर्णस्य उच्चारणकालः। त्रुटितः प्राणपर्यन्तं कालमानम् उत्तरोत्तरं सूक्ष्मात् स्थूलतरं भवति। किञ्चित् स्थूलतराणि कालमानानि एवं सन्ति। पश्यन्तु तावत्। षड् प्राण विभाजित षष्ठीविपलम्। षष्ठीविपल इत्युक्ते एकफलम्, षष्ठीफलम् इत्युक्ते एक घटी, षष्ठीघटी इत्युक्ते एक नाक्षत्रम् अहोरात्रं 24 होरा। द्विपूर्णांक एक विभाजित 2 घटी इत्युक्ते एक होरा। 30 अहोरात्मकम् एकं मासः, 12 मासात्मकः एकं वर्षम् इति तु समायाति। अन्यग्रन्थेषु कालमानम् इत्यस्य प्रतिपादनं वर्तते। संस्कृतसाहित्यस्य अन्यग्रन्थेष्वपि कालमानस्य निरूपणं दृश्यते। अत्र कतिपय कालमानानि प्रस्तुतानि सन्ति। पश्यन्तु तावत्। श्रीमद्भागवते वर्णितं यत् कालमानं वर्तते तद्वर्तते। अस्य विवेचनं क्रियते मया यत् कालविवेचनं सूक्ष्मात् स्थूलोन्मुखं प्राप्यते। कालस्य परमसूक्ष्मानं परमाणुः अणुः वा भवति। अणुमानात् कालमानम् एवं प्राप्यते। पश्यन्तु तावत् आलेख्येऽस्मिन्। त्रि-अणुः अर्थात् त्रसरेणुः प्रकाशकिरणेषु गोचराः धूलिकणाः। त्रित्रसरेणुकालः इत्युक्ते एकत्रुटिकालः, शतत्रुटिकालः इत्युक्ते एकवेधः, त्रिवेधः इत्युक्ते एकलवः, त्रिलवः इत्युक्ते एकनिमेषः, त्रिनिमेषः इत्युक्ते एकक्षणः, पञ्चक्षणः इत्युक्ते एककाष्ठा। अनेनैव प्रकारेण 15 काष्ठा इत्यनेन एक लघु, 15 लघु इत्युक्ते एक नाडिका, द्विनाडिका इत्युक्ते एक मुहूर्तः, 6-7 नाडिका इत्युक्ते एक प्रहरः, 8 प्रहर इत्युक्ते एक अहोरात्रं, 15 अहोरात्रम् इत्युक्ते एक पक्षः, द्विपक्षः इत्यनेन एक मासः, पित्रम् अहोरात्रं वा, द्विमासः इत्यनेन एक ऋतुः, षड्मासः इत्युक्ते एक अयनं, द्विअयनम् इत्युक्ते एक वर्षं, दैवम् अहोरात्रं वा, शतवर्षं मनुष्याणां परमायुः। 63 षष्ठ्युत्तर 300 वर्षम् इत्युक्ते एक दिव्यवर्षम्। अनेनैव प्रकारेण 1-2-0-0-0 दिव्यवर्षम् इत्युक्ते एक चतुर्युगमानं भवति। तदनन्तरं सत्य त्रेता द्वापरकलियुगानां कालमानं कल्पस्य कालमानानि अन्यानि च कालमानानि प्रतिपादितानि सन्ति। महाभारते वर्णितानि कालमानि कानि च सन्ति। महाभारते हरिवंशपुराणे च निमेषकाष्ठा कालमानात् ब्राह्ममानम् अहोरात्रपर्यन्तं कालमानं वर्णितम् अस्ति। तत्तु एवमस्ति। पश्यन्तु तावत्। 15 निमेषः इत्युक्ते एक काष्ठा, 30 काष्ठा इत्युक्ते एक कला, 30 कला इत्युक्ते एक मुहूर्तः, 30 मुहूर्तः इत्युक्ते एक अहोरात्रं, 30 अहोरात्रम् इत्युक्ते एक दिनं, 30 दिनम् इत्युक्ते एक मासः, पित्रम् अहोरात्रं, 12 मासः इत्युक्ते एक संवत्सरः, एक वर्षम्, एक दिव्यम् अहोरात्रम्। अनेनैव प्रकारेण चतुर्युगादिकानां वर्णनं सतयुगं, त्रेतायुगं, द्वापरयुगम् एवं च कलियुगम् इत्यादिकानां वर्णनं वर्तते। एवं तत्र मनुस्मृतिरपि निमेषतः ब्रह्मणः अहोरात्रपर्यन्तं कालमानं विवेचितम् अस्ति। वस्तुतः कालमानस्य बोधकशब्दाः सन्ति कानिचित्। कालशब्दः समयस्य पर्यायः। मूलतः कालः अविच्छिन्नोऽस्ति। व्यवहारदृशा कालस्य भेदाः भवन्ति। भूत, वर्तमान, भविष्यकालस्तु लोके प्रसिद्ध एव। संवत्सरः वर्षं वा मासादियुक्तः कालविशेषोऽस्ति। संवत्सरे अयन, मास, ऋतुप्रभृतयः भवन्ति। वर्ष तत्र वर्षम् अयनद्वययुक्तं भवति। उत्तरायणं दक्षिणायनं च। एकस्मिन् अयने सूर्यः ऋतुत्रयाणाम् उपभोगं करोति। एकस्मिन् ऋतुकाले द्विमासो भवतः। मासः 30 तिथिसमन्वितः भवति। एवं ज्योतिषग्रन्थेषु अन्यग्रन्थेषु च कालमानं वैशद्येन प्रतिपादितम् अस्ति। तदनन्तरं किं भवति यत्
अनेनैव कालमानेन जगतस्य व्यवहारः प्रचलति एव। येषु नवविधमानेषु वस्तुतः चतुर्विधमानानाम् उपयोगः मानवजीवने संजायते। अर्थात सौरमानेन, चांद्रमानेन, नक्षत्रमानेन एवञ्च तत्र सावनमानेन मानवस्य व्यवहारः प्रचलति एव। अनेनैव प्रकारेण पाठेऽस्मिन् एते विषयाः प्रतिपादिताः सन्ति। पश्यन्तु तावत् पाठस्यास्य का वर्तते सारांशिका। ज्योतिषशास्त्रस्य अपरं नाम कालविधायकशास्त्रं वर्तते। कालः द्विविधो भवति, मूर्तः अमूर्तश्च। मूर्तकालः तत्र फलकालात् क्षणाद्वा प्रारभते। अस्मिन् दिवस, रात्रि, पक्ष, मास, अयन संवत्सरादिकाः आगच्छन्ति। ऋते च देवासुरयोः अहोरात्रं, पितरम् अहोरात्रं, मनुष्याणाम् अहोरात्रं च भवति एव। ज्योतिषे नवधा कालमानानि ब्राह्म, दिव्य, पितृ, प्राजापत्य, गौरव, सौर, सावन, चांद्र, नक्षत्र संज्ञकानि भवन्ति। एतदतिरिक्तं महायुगमानं, मनुमानं, ब्राह्ममानं, कल्पमानं, चतुर्युगमानं, मनवन्तरकालः, कल्पप्रभृतयः तत्र सन्ति। अमूर्तकालस्य, सूक्ष्मकालस्य वा प्रयोगः व्यवहारकाले सम्भवं नास्ति। एषः मूर्तकालस्य सूक्ष्मावयवोऽस्ति। एतेषां वर्णनं विविधग्रन्थेषु प्राप्यते। एवं ज्योतिषशास्त्रे अन्येषु पुराणादिषु च विस्तरेण कालमानानि प्रतिपादितानि सन्ति। इत्यनेन प्रकारेण पाठस्यास्य सारांशरूपेण अध्ययनम् अस्माभिः कर्तुं शक्यते। इत्यनेन प्रकारेण पाठस्यास्य अत्रैव परिपूर्तिः भवति इत्युक्त्वा प्रणमामि, विरमामि। जयतु संस्कृतं, जयतु भारतम्।